गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तं वन्दे गुरु परम्पराम्। परम सम्माननीयाः व्यासश्री परिवारस्य सदस्याः भगवद्विधानां विदुषामेव साक्षात् कृपाकटाक्षेण भगवत्याः शारदाम्बिकायाः परम्परया एव कृपाकटाक्षेण व्यासश्री ज्ञानदीप यात्रायाः अव्याहता गतिः इदानीं यावत् प्रचलति। तत्र संस्कृत शास्त्राणां पोषणार्थं संवर्धनार्थं तात्विक चिन्तनार्थं अस्माभिः अयं प्रयासः कृतः। अत्र यात्रायां प्रायशः भारतस्य लब्धप्रतिष्ठाः विद्वांसः समागत्य तेषां मतम् उपस्थापितवन्तः, उपस्थापयन्ति, उपस्थापयिष्यन्ति च। न एतत् अपितु अस्याः यात्रायाः महत्त्वं भवति। अत्र यस्तावत् वाचकः भवति, विषयस्य उपस्थापकः भवति, ततोपि अधिकतया विद्वत् सागरे मज्जमानः विद्वांसः श्रोतारः भवन्ति। प्राचार्याः, आचार्याः, कुलपतयः, पूर्वकुलपतयः, गवेषकाः, वरिष्ठाः एव अस्माकं श्रोतारः, वक्तारश्च। अतः अस्याः व्याख्यानमालायाः स्वातन्त्र्यं सम्पूर्ण विश्वे वर्तते एव। अद्य अस्मिन् क्रमे अस्माभिः एकस्य दुरूह तत्त्वस्य वा दुरूह शास्त्रस्य पर्यालोचनं करिष्यते। मीमांसा शास्त्रम्। प्रायशः मीमांसा शास्त्रस्य पाठकाः, पर्यालोचकाः इदानीं न सन्ति। अस्माभिः सह संयुक्ताः सन्ति युवानः विद्वांसः डॉक्टर राजेश कुमार गुर्जर महोदय। इमे लाल बहादुर शास्त्री संस्कृत केन्द्रीय संस्कृत विश्वविद्यालयस्य मीमांसा विभागे अध्यापकाः सन्ति, तलस्पर्शी विद्वांसः सन्ति। इतः पूर्वम् अस्माभिः सह तेषां तु संयोगः आसीत्। अद्य तु साक्षात् एव तेषां मुखारविन्दात् मीमांसा तत्त्वम् आधारीकृत्य या सरस्वती आगमिष्यति तां सरस्वतीं श्रावं वयं तावत् आनन्दिताः भविष्यामः, नास्त्यत्र सन्देहस्य अवसरः। अस्तु तर्हि अस्माभिः सह संयुक्ताः सन्ति भारतवर्षस्य केरलतः सन्ति नारायण महोदयाः, पूर्णचन्द्र महोदय हरियाणातः सन्ति, राजस्थानतः सन्ति, प्रशांत कुमार मोहला महोदय वेस्ट बेंगल सन्ति, ओडिशा तो सुनील महोदय सन्ति, विश्वनाथ महोदय दिल्लीतः, इंद्र कुमार महोदय मणिपुरतः, अन्येपि बहवः विद्वांसः अस्माभिः संयुक्ताः सन्ति। पुनश्च ते आगमिष्यन्ति बहवः विद्वांसः। प्रशांत कुमार मोहला महोदय अस्माकं संयोजकः, वरिष्ठः अध्यापकः व्याकरण विभागस्य। दुर्गासन रथ महोदय सन्ति उत्तराखण्डतः। ते एव वैदिकमङ्गलाचरणे अस्माकं कार्यविघ्नं सदा सर्वदा एव घ्नन्ति। अतः इदानीम् अहं सम्प्रार्थे दुर्गाशरण रथ महोदय वैदिकमङ्गलाचरणेन एव अस्माकं कार्यविघ्नं दूरीकुर्वन्तु। ततः प्रशांत कुमार मोहला महोदय अग्रे सारयिष्यति। श्री गुरुभ्यो नमः। हरिः ओम्। विष्णोः कर्माणि पश्यत यतो व्रतानि पश्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवीव चक्षुरातोतम् पुनस्त्वादित्या रुद्रावसवः समन्धताम् पुनर्ब्रह्माणो वसुनीथयज्ञैः घृतेन त्वन्तन्वं वर्धयस्व सत्याः सन्तु यजमानस्य कामाः। हरिः ओम्। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः
महर्षि वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः श्रीमन्तः हरेकृष्ण सत्पथि महोदयाः। भवन्तः जानन्ति अयं कार्यक्रमः तेषाम् अनुप्रेरणया तेषाम् आशीर्वादेन एव प्रचलति। कार्यक्रमस्य प्रारम्भे ते अस्माकं समेषां कृते आशीर्वचनं प्रयच्छन्ति अपि च अस्य कार्यक्रमस्य उद्देश्यं प्रतिपादयन्ति। इति हेतोः कार्यक्रमस्य प्रारम्भे तेषाम् आचार्यपादानां चरणकमलयोः नतिततिः विनिवेदयामि। अत्र तेषां स्वागतं करोमि। अपि च अस्य कार्यक्रमे अपरे ये भवन्ति अस्माकम् आचार्याः ते भवन्ति नैकेषु शास्त्रेषु कृतभरि परिश्रमाः विद्वत्तल्लजाः कविकोकिलाः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः जे तावत् अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतं व्याहरन्ति कवितामाध्यमेन। भवन्तः प्रति रविवासरं शृण्वन्ति तेषां कृते अहम् अत्र स्वागतं करोमि। तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः वस्तुतः ते भवन्ति छात्रवत्सलाः अस्माकं समेषां परिचिताः। नैकेषु शास्त्रेषु कृतभरि परिश्रमाः बुद्धेश्वर षडङ्गी महोदयाः अस्य कार्यक्रमम् आयोजयन्ति। यत्र कुत्रापि निवसन्तु नाम प्रति रविवासरं यथाकालं ते विभिन्नान् आचार्यपुरुषान् आधारपुरुषान् आहूय सम्यक्तया कार्यक्रमं परिचालयन्ति। इति हेतोः तेषामपि अत्र अहं स्वागतं करोमि। महदिदं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य जे आधारपुरुष रूपेण अत्र विराजिताः सन्ति ते भवन्ति आचार्याः राजेश कुमार गुर्जर महोदयाः। इमे लाल बहादुर शास्त्री केंद्रीय संस्कृत विश्वविद्यालये मीमांसा विभागे आचार्यत्वेन कार्यं कुर्वन्ति। अद्य तेषाम् आलोच्य विषयः वर्तते मीमांसा शास्त्रस्य लोकोपयोगिता। वयं जानीमः 14 विद्यासु मीमांसा भवति एका विद्या। तस्या विद्यायाः लोकोपयोगिता कथं वर्तते अद्य वयं शृण्मः। इति हेतोः व्यासश्री परिवार पक्षतः तेषाम् आधारपुरुषाणाम् अहमत्र स्वागतं करोमि। अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं जे प्रति रविवासरं वैदिक ध्वनिं वेदमन्त्रम् उच्चारयन्ति ते भवन्ति अस्माकं समेषां परिचिताः अनुजकल्पः दुर्गाशरणरथ महोदयाः। इदानीं ते रेलयानमध्ये सन्ति तथापि यथा समयम् आगत्य ते वेदमन्त्रम् उच्चारितवन्तः। इति हेतोः तेषामपि अत्र अहं साधुवादं प्रकटयामि। अस्तु अग्रे गच्छामः। इदानीम् अहं पश्यामि अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः अद्य मन्ये न सन्ति। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोदचन्द्र मिश्र महोदयान् ते अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतं कुर्वन्तु। आचार्य। चतुर्मुखमुखं भोजवनहंसवधुर्ममः मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः अध्यक्षपादाः उपस्थिताः भारतवर्षस्य सर्वे विद्वद्भौरेयाः अस्माकं परमं सौभाग्यं यत् व्यासपीठं व्यासश्री नामकम् अनुष्ठानमिदं प्रति रविवासरं नवीनं विषयं उदरीकृत्य
नवीनं नवीनं कार्यं समायोजयति यत् फलतः वयं स्वगृहे उपविश्य अद्भुतानां विषयाणां प्रवक्तॄणां च वक्तव्यं शृण्मः। न केवलं शृण्मः अपितु परमानन्दसागरे निमज्जामः। एतदर्थम् एवं भूतस्य अनुष्ठानस्य ये भवन्ति अध्यक्षपादाः आचार्याः प्रोफेसर डॉक्टर हरे कृष्ण शतपथी महाभागाः येषां अध्यक्षेण इदम् अनुष्ठानं प्रचलति। एवं भूतानां विश्वविख्यातानां विदुषाम् अध्यक्षेण यतः एवं भूतम् अनुष्ठानं प्रचलति तदर्थम् अनुष्ठानमिदं विश्वविख्यातं सम्प्रति विभाति। तेषाम् अध्यक्षपादानां कार्यक्रमस्य प्रारम्भे वयं स्वागतं कुर्मः। व्यासस्त्रीर्विश्वविख्याता येषाम् अध्यक्षकारणात् सानन्दं स्वागतं तेषां हरे कृष्ण विपस्थिताम्। अध्यक्षाणां स्वागतं कृत्वा वयं तदनन्तरं स्वागतं कुर्मः वेद विदुषां यतः वेदवाणी श्रवणात् परम् अपूर्वा काचित् भावधारा अस्माकं सर्वेषाम् उत्पद्यते। हृदयं पवित्रतां भजते। श्री दुर्गा शरण महोदयाः तेषां वयं स्वागतं कुर्मः। श्री दुर्गा शरणाख्यानां श्रीमतां वेदधीमतां सस्नेहं स्वागतं कुर्वे व्यासपीठे बुधान्विते। एते महोदयाः सम्प्रति वयं श्रुतवन्तः यत् रेलयाने सन्ति तथापि अस्माकं कार्यक्रमस्य व्याघातम् एव दूरयन्ति वेदध्वनिना। तेषां वयं स्वागतं कुर्मः। पुनश्च जानन्ति भवन्तः व्यासश्री नामकस्यानुष्ठानस्य नवीनानां कार्याणां सम्प्रति यद्वयं शृण्मः तदर्थं ये मूलकारणभूताः सन्ति बुद्धेश्वर षडङ्गिनः तेषां वयं स्वागतं कुर्मः। समन्वयक महोदयानां येषां प्रचेष्टया वन्द्या व्यासश्रीर्नित्यनूतना सादरं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां। सर्वदा नवीनतां भजते येषां प्रचेष्टया तेषां बुद्धेश्वर षडङ्गिनां वयं स्वागतं कुर्मः। पुनश्च अद्य आधारपुरुषाः सन्ति डॉक्टर राजेश कुमार गुर्जर महोदयाः। आधारपुरुषाणां विषयः निर्वाचितोऽस्ति मीमांसा शास्त्रस्य लोकोपयोगिता। अत्यन्तम् उपादेयोऽयं विषयः। तद्विषये श्रोतुं सर्वेषाम् उत्कण्ठा प्रवर्धते। अतः तेषाम् आधारपुरुषाणां वयं स्वागतं कुर्मः। डॉक्टर राजेश कुमाराणां गुर्जराणां सुमेधसां मीमांसा शास्त्रविदुषां स्वागतं व्यासमण्डपे। अस्मिन् व्यासमण्डपे वयं तेषां स्वागतं कुर्मः। पुनश्च पश्यामः अस्माकं संयोजक महोदयाः प्रशांत कुमार महला महोदयाः सन्ति। तेषामपि वयं स्वागतं कुर्मः। ते यथाकालम् आगत्य अत्र संयोजना कर्मणि संलग्नाः भवन्ति। सादरं सल्लादं स्वच्छाहम्। अतः तेषामपि वयं स्वागतं कुर्मः। प्रशांत नाम्ना लसतां बुधानां संयोजकानां शुभभावनानां सुस्वागतं स्वागतमत्र कुर्वे श्रीव्यासपीठे बुधराजिवन्द्ये। एवं भूते महनीये कार्यक्रमे के सन्ति तेषां नाम गणनं न कार्यम् अपितु समग्रस्य भारतस्य अवलोकनं कर्तव्यम्। समग्रस्य भारतवर्षस्य महीयांसः विद्वांसः अत्र समवेताः सन्ति। तेषामपि वयं स्वागतं कुर्मः।
व्यासस्त्रीपक्षतः श्रीव्यासपीठं मधुरं मनोज्ञं जेषाम्बुधानां समुपागमन् सुस्वागतं स्वागतमत्र तेषां विद्याधराणां नवभास्कराणाम्। अत्र विद्याधराः सन्ति, विद्वांसः सन्ति, नवभास्कराः अपि सन्ति, नवीनाः उदयपथे वर्तमानाः विद्वांसः, युवानः, गवेषकाः, अध्यापकाः अपि संलग्नाः सन्ति। अतः सर्वेषां उपस्थितानां विदुषाम् एकेन पद्येन स्वागतं कृतम् अस्माभिः। श्रीव्यासपीठं मधुरं मनोज्ञं जेषाम्बुधानां समुपागमन् सुस्वागतं स्वागतमत्र तेषां विद्याधराणां नवभास्कराणाम्। नवीनोऽयं विषयः सर्वेषाम् उत्कण्ठां प्रवर्धयति। अतः नाधिकं वक्तुकामाः वयम् अत्रैव विरमामः। जयतु भारतं, जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवताम् एतत् स्वागतवचनम् अस्माकं समेषां कृते प्रेरणादायकम् इत्यत्र नास्ति सन्देहस्य लेशः। अत्र ये सर्वे गवेषकाः सन्ति, मार्गनिर्देशकाः सन्ति, तेषां कृते मम अयम् अनुरोधः, भवन्तः पश्यन्ति कथम् अस्माकम् आचार्याः झटित्येव श्लोकान् विरचय्य उपमादि अलङ्कारैः सह अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं व्याहरन्ति इति हेतोः तेषां कण्ठे साक्षात् सरस्वती विराजते इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः पुनः एकवारम् अस्माकं गुरुचरणानां चरणकमलयोः नतिततिः विनिवेद्य अग्रे इदानीम् अहं पश्यामि अस्माकं सभापतयः मन्ये अद्य अनुपस्थिताः सन्ति। इति हेतोः वयं साक्षात् विषयप्रवेशं कुर्मः। इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् आचार्यान् राजेश कुमार गुर्जर महोदयान् भवन्तः भवतां विषयम् उपस्थापयन्तु। अद्य तेषां विषयः वर्तते मीमांसा शास्त्रस्य लोकोपयोगिता। आचार्याः। लक्ष्मीनाथ समारंभां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्ताय नमः सोमार्थधारिणे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। नमः सभाये। वस्तुतः अस्य महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र इति अनेन केन्द्रेण तथा च व्यास श्री शत ज्ञानदीप व्याख्यानमालायाः तृतीय पुष्पे भारतीय ज्ञान परंपरा इति विषयम् अवलम्ब्य इयं या व्याख्यानमाला प्रचलति अस्याः संरक्षकाः एवं च सभापतयः आचार्याः अस्माकं गुरवः एवं च प्रशासनकुशलाः आचार्याः प्रोफेसर हरेकृष्ण सत्पथी महाभागाः तेषां चरणकमलयो अहं सर्वादौ प्रणामाञ्जलिं विनिवेदयामि। तदनन्तरं अत्र स्वागत वचांसि निवेदितवन्तः आचार्याः प्रमोद चंद्र मिश्र महाभागाः एवं च अस्य कार्यक्रमस्य समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गी महाभागाः तथा च अस्य सत्रस्य सञ्चालकाः आचार्याः प्रशान्त महाभागाः सर्वानपि अत्र उपस्थितान् आचार्यान् अहं प्रणम्य तदनन्तरं वस्तुतः मीमांसा शास्त्रस्य उपयोगिता लोकोपयोक्ता इति अयं शीर्षकः मया स्वीकृतः। वस्तुतः शास्त्राणां सर्वेषामपि लोकोपयोक्ता सिद्धा एव वर्तते। यतोहि यदि शास्त्राणां तथा लोकोपयोक्ता न स्यात् तर्हि न शास्त्राणि तथा लोके एवं शास्त्राणाम् अध्ययनम् अध्यापनं
इयं या अस्माकं शास्त्रपरम्परा वर्तते अतीव प्राचीना परम्परा, सा एवं रूपेण संरक्षिता सुरक्षिता न स्यात्। अतः शास्त्राणां लोकोपयोक्ता सर्वदा सर्वदा एव सिद्धा वर्तते एव। तत्र मीमांसाशास्त्रस्य वस्तुतः अध्ययनं सर्वत्र यथा अन्येषां शास्त्राणां वर्तते तथा न वर्तते। क्वचित् सर्वासु संस्थासु अपि मीमांसाशास्त्रस्य अध्ययनम् अध्यापनं नास्ति। यत्र वर्तते तत्रापि तथा स्थितिर्नास्ति अध्ययन अध्यापनस्य, यतोहि तथा परिवेशाभावः एवं च बहूनि तथा कारणानि सन्ति। अतः एतादृश विरलशास्त्रस्य अस्माभिः किञ्चित् चर्चा अद्य क्रियते। वस्तुतः अहमपि तथा मीमांसाशास्त्रं किञ्चिदेव जानामि। तद् किञ्चित् मया यः प्रयासः अत्र विहितः तं प्रयासं भवतां सर्वेषामपि पुरतः स्थापयामि। तत्र कदाचित् केचन दोषाः स्युः तर्हि क्षन्तव्याः अयं जनः। मीमांसा इति पदम् एव यदा श्रूयते तर्हि मीमांसा इति मानपूजायाम् इति धातोः निष्पन्नः भवति अयं मीमांसा इति शब्दः। तत्र पूजार्थकः अयं मीमांसा शब्दः, यतोहि पूजितवेदविचारस्य एव विचारकः भवति मीमांसा इति। तत्र वेदवाक्यानाम् एव विचारः मीमांसाशास्त्रे क्रियते। अतः न तत्र सन्देहः यत् पूजार्थक मीमांसा शब्दः इति। तत्र मीमांसा शब्दस्य प्राचीनता विषये अपि कश्चन श्लोकः लभ्यते। ब्रह्मा प्रजापते मीमांसां प्रोवाच सोऽपि इन्द्राय सोऽपि आदित्याय स च वसिष्ठाय सोऽपि पराशराय पराशरः कृष्णद्वैपायनाय सोऽपि जैमिनये। तदनन्तरम् आचार्याणां या परंपरा। अतः एवं परंपरारूपेण मीमांसाशास्त्रं प्रवर्तमानं वर्तते। तत्र मीमांसकाः वेदस्य अपौरुषेयं स्वीकुर्वन्ति, यतोहि सर्वमपि वेदाध्ययनं गुरुमुख अध्ययनपूर्वकं वेदाध्ययन सामान्यात् अधुना अध्ययनं यावत्। एवं या गुरुमुख परंपरा वर्तते तेनैव वेदस्य अपौरुषेयत्वं स्वीकुर्वन्ति। मीमांसायाः वस्तुतः यदि प्रयोजनं यदि वयं पश्यामः तर्हि बहूनि प्रयोजनानि सन्ति। तत्र मुख्यं प्रयोजनं भवति धर्माधर्मबोधः, एवं च तेन कर्तव्य अकर्तव्यबोधः। अनन्तरं तार्किकी व्याख्या अपि मीमांसाशास्त्रेण क्रियते। अनन्तरं यज्ञस्य कर्मकाण्डस्य यद् महत्त्वं वर्तते तद् मीमांसाशास्त्रेण एव ज्ञातुं शक्यते। एवं च अनुष्ठानं नियमनं च यथा विनियोगविधि संदर्भे अंगांगी भावः निरूप्यते। तत्र अनुष्ठानस्य के अंगाः कानि अंगानि भवन्ति तत् सर्वमपि निरूप्यते मीमांसाशास्त्रद्वारा एव। तत्र मीमांसायाः प्रयोजनविषये उच्यते धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम्। वस्तुतः कश्चन कालः आसीत् यदा बौद्धानां प्रभावः अधिकः आसीत् अस्माकं भारतदेशे। तदानीं या यत् कर्मकाण्ड या अस्माकं संस्कृतिरासीत् तत्र कश्चन आक्षेपः आगतः यत् जनानां तत्र विश्वासः किञ्चित् न्यूनः सञ्जातः, एतस्य फलं भवति वा न वा, एतादृशं किञ्चित् कश्चन आक्षेपः। तदानीं मीमांसाशास्त्रद्वारा एव एतादृश सन्देहानां निवारणं कृतम्। तत्र वैदिक कर्मसु पुरुषप्रवृत्त्यर्थं वेदवाक्यानां व्याख्यायाः चर्चायाः आवश्यकता अभूत्। तत्र सामान्य जनेषु न कश्चन भ्रमः भवेत्। अतः मीमांसायाः मुख्यं प्रयोजनं तत्र धर्मज्ञानम् इति वर्तते। कर्मकाण्ड भागस्य मीमांसा व्याख्यां करोति मीमांसाशास्त्रम्।
येन धर्मानुष्ठानादि यज्ञादि क्रियाणां सार्थकतामपि मीमांसाशास्त्रमेव निरूपयति। मीमांसाशास्त्रविषये यद्यपि न्याय मीमांसा इति शास्त्राणां शास्त्रम् एतद् दर्शनशास्त्रं भवति। अतः पुरुषार्थचतुष्टयस्य सिद्ध्यर्थं प्रतिष्ठितं भवति। परन्तु शास्त्रान्तरस्य परिज्ञाने प्रक्रियाशास्त्रस्य च ज्ञाने न्याय मीमांसाशास्त्रयोः अत्यधिकं महत्त्वं वर्तते। अत एव चतुर्दश आचार्यैः इदानीमेव उक्तं प्रशान्तमहोदयैः, चतुर्दश विद्यासु मीमांसाशास्त्रस्य गणनं क्रियते। पुराण न्याय मीमांसा धर्मशास्त्रांग विस्तृताः वेदाः स्थानानि विद्यानां धर्मस्य चतुर्दश। एतादृश चतुर्दश विद्यासु मीमांसाशास्त्रस्य अन्तर्भावः क्रियते। एवं च प्रसिद्धम् एकं विशेषणं शास्त्रे उच्यते पदवाक्य प्रमाणज्ञः इति। तत्र पद इति इत्यनेन व्याकरणशास्त्रम् एवं च वाक्य इत्यनेन मीमांसाशास्त्रस्य ग्रहणं क्रियते। तेन वाक्यशास्त्रम् इत्यपि मीमांसाशास्त्रस्य नाम वर्तते। एवं च प्रमाणाधारेण पदार्थानां चिन्तनं न्यायशास्त्र अभिप्रेतम् इति उच्यते। एतेषु शास्त्रेषु व्युत्पन्नः अन्यस्य कस्यापि शास्त्रस्य परिज्ञाने सः समर्थः भवति। यदि सः वाक्यार्थ निर्धारणे सः यदि सक्षमः तर्हि वाक्यार्थ निर्धारणेनैव मीमांसाशास्त्रस्य वाक्यशास्त्रमिति नाम अभिहितम्। वेदवाक्यानाम् अर्थनिर्धारण हेतुभूतं वर्तते मीमांसाशास्त्रम्। अतः तात्पर्यटीकायां वाचस्पतिमिश्रेण उक्तं मीमांसासंज्ञकस्तर्कः सर्ववेदसमुद्भवः इति। मीमांसायाः वेद इति संज्ञा तत्र विहिता वर्तते। अनन्तरं मुख्यं यत् प्रयोजनमुक्तं धर्मे प्रमीयमाणे हि वेदेन करणात्मना इति कर्तव्यताभागं मीमांसा पूरयिष्यति। धर्मस्य परिज्ञाने वेद एव असाधारणं कारणं भवति। तत्र चोदनालक्षणो धर्मः इति सूत्रेण अपि चोदना एव तत्र प्रमाणं भवति, न तु अन्यानि प्रमाणानि तत्र धर्मे भवन्ति। तत्र अतः इति कर्तव्यताभागं तावत् पूरयति मीमांसाशास्त्रमेव। कथं कर्तव्यमिति तत्सर्वमपि मीमांसाशास्त्रमेव पूरयति। एतादृश मीमांसाशास्त्रस्य विचारशास्त्रस्य उल्लेखः न्यायमालायामपि लभ्यते। विचारशास्त्रं नारभ्यम् आरभ्यं वाति संशयः इति आदौ तत्र लिखितं वर्तते। तस्य विचारोपायभूतं न्यायनिबन्धनं मीमांसाशास्त्रम् आरब्धव्यम् इति प्रकरणपञ्चिकायामपि एतस्य उल्लेखः लभ्यते। अतः तस्य निमित्तपरिष्टिः इति जैमिनीयसूत्रेण एतादृश मीमांसाशास्त्रस्य विचारशास्त्रस्य आरम्भः कर्तव्यः इति तत्र अस्मिन् सूत्रे व्याख्यायां वर्तते। श्लोकवार्तिके वस्तुतः मीमांसाशास्त्रस्य कीदृशं महत्त्वं वर्तते एतस्य शास्त्रस्य यदि तथा दुर्ज्ञानं वा अन्यथा ज्ञानं भवति तर्हि कः दोषः इति चेत् तत्र उच्यते विद्यान्तरेषु नाप्येतद् यद्यपि इष्टं प्रयोजनम् अनर्थप्रापणं तावत् तेभ्यो नाशङ्क्यते क्वचित् मीमांसायां तु इह अज्ञाते दुर्ज्ञाते अविवेकतः न्यायमार्गे महान् दोषः इति न्याययत्नोपचर्यता। अन्येषामपि शास्त्राणां कदाचित् अन्यथा ज्ञानं भवति तर्हि तथा दोषः न भवति, किन्तु यदि मीमांसाशास्त्रस्य ज्ञाने कश्चन दोषः भवति तर्हि तत्र महान् दोषः इति तावत् श्लोकवार्तिकस्य आरम्भे एव उक्तं वर्तते। एवं रूपेण मीमांसाशास्त्रस्य एतादृश प्रयोजनानि अस्माभिः द्रष्टुं शक्यन्ते।
मीमांसाशास्त्रे तावत् सहस्राधिक अधिकरणानि वर्तन्ते। तत्र प्रत्येकस्मिन्नपि अधिकरणे कश्चन एकैकः न्यायः निरूपितः। एते न्यायाः वस्तुतः लौकिकन्यायाः एव, ते एव न्यायाः शास्त्रे निबद्धाः। एतेषां न्यायानां लोके तादृशमेव महत्त्वं वर्तते यथा कश्चन अक्ताः शर्कराः उपददाति इति वाक्यं वर्तते, वेदवाक्यं। तत्र साधनं द्रव्यं किमिति जिज्ञासा भवति। तत्र निर्देशः नास्ति, अतः कश्चन सन्देहः भवति यत् जलेन सञ्चनं कर्तव्यम् अथवा तैलेन यत्किञ्चित् द्रव्यम् उपयुज्य अञ्जनं कर्तव्यम् इति तत्र सन्देहः भवति। तत्र काचित् व्यवस्था भवेत् इति तेजो वै घृतम् इति अर्थवादवाक्येन तावत् निर्णीयते यत् घृतेनैव अञ्जनं कर्तव्यम्। मम अयम् अभिप्रायः यत् एतादृश अर्थनिर्णये मीमांसाशास्त्रमेव तावत् उपकरोति अस्मान्। यदि मीमांसाशास्त्रम् एतादृश अर्थनिर्णयं न करोति तर्हि तत्र सन्देहस्य निवारणं कदाचित् न स्यात्। अतः एतादृश सन्देहनिवारणार्थम् एतादृश मीमांसाशास्त्रस्य एते न्यायाः अस्मान् उपकुर्वन्ति। तत्र वस्तुतः बहवः न्यायाः सन्ति। मया केचन न्यायाः अत्र सङ्कलिताः, तान् अहम् उपस्थापयामि। कश्चन न्यायः वर्तते नष्टास्वदग्धरथन्यायः इति मीमांसायाम् उपलभ्यते। तत्र अयं न्यायः किं वदति इत्युक्ते द्वयोः जनेयोः पृथक् रूपेण कश्चन प्रवासः आरब्धः। तत्र द्वयोः अपि पृथक् रथ आस्ताम्। तत्र मार्गे एकस्य जनस्य रथः नष्टः, एवं च अपरस्य तावत् अश्वः मृतः। तर्हि अग्रे तयोः गमनं कथं भवति इति चेत् तयोः परस्पर आकाङ्क्षा अस्ति। एकस्य कृते अश्वस्य आकाङ्क्षा, अपरस्य रथस्य आकाङ्क्षा। अयमेव विषयः प्रकरणे आगच्छति, उभय आकाङ्क्षा सहितम् इति। तत्र परस्पर उभयोः आकाङ्क्षा भवति चेत् द्वयोः तत्र गम्यस्थानं प्राप्तुं शक्यते इति। यतोहि द्वयोः अपि गम्यस्थानम् एकमेव, अतः परस्पर रथाश्वयोः योजनेन ते स्वगम्यस्थानं प्राप्तवन्तः। इयं कथा वस्तुतः महाभाष्ये अपि लभ्यते। एवं लोके परस्पर योग्य विनियोगेन कार्यसिद्धिः दृश्यते इति लोके अपि एतादृश उदाहरणानि अस्माभिः बहुधा अवलोक्यन्ते। तत्र परस्पर यदि द्वयोः आकाङ्क्षा अस्ति, एकस्य अपेक्षा वर्तते, अन्यस्य तदपेक्षा, तर्हि द्वयोः मेलनेन कार्यसिद्धिः दृश्यते। एवमेव कश्चन अपरः न्यायः दृश्यते, काकाक्षिगोलकन्यायः इति। तत्र यथा काकः एकया चक्षुषा पश्यति, तत्र एका क्रिया द्व्यर्थकरी भवति इति एतस्य एव उदाहरणं भवति। तत्र काकः एकया चक्षुषा पश्यति, तत् यत्र द्रष्टव्यं तत्र एकमेव चक्षुः भ्रामेति काकः। तत्र एकेन एव नेत्रेण सह नेत्रद्वयस्यापि कार्यं करोति। तथैव एका क्रिया एव द्व्यर्थकरी भवति। एतद् लोके अपि एतादृशम् उदाहरणम् अस्माभिः अवलोक्यते एव। एवं च तत्र कश्चन न्यायः अस्ति, काशकुशालम्बनन्यायः। यथा जले प्लवनसमये यदि निमज्जनभीत्या मनुष्यः भवति, तदानीं यदि कश्चन लघु आधारः अपि, तृणस्य अपि आधारः अस्माकं कृते लभ्यते चेत् तेनैव सः बहिरागन्तुं शक्नोति। अतः तादृश अनुभवः अस्माकं लौकिकजीवने, दैनन्दिनजीवने अपि अस्माभिः प्राप्यते एव। एवं रूपेण बहवः न्यायाः मीमांसाशास्त्रे वर्णिताः, तेषां लोकोपयुक्ता, यतोहि ते एव न्यायाः लोके अपि अस्माभिः दृश्यन्ते।
एवं च अर्थवादाधिकरण न्यायः एकः तत्र अर्थवादाधिकरणे एतस्य वर्णन एतद् लभ्यते। तत्र अर्थवादाधिकरणे विधेयस्य स्तुतिः क्रियते, यथा वायव्यं श्वेतम् आलभेत भूतिकामः वायुर्वै क्षेपिष्टा देवता इति वायुः क्षिप्रगामिनी देवता इति वायोः तत्र स्तुतिः कारणात् अयं स्तुतिः क्रियते। तथैव यदि वयं अस्माकं दैनन्दिनजीवने पश्यामश्चेत् अस्माकं दूरदर्शने वा अन्यत्र आपणे वा कश्चन पदार्थः तस्य यदि स्तुतिः क्रियते चेत् अस्माकं मनः तत्रैव गच्छति, तमेव पदार्थं वयं स्वीकुर्मः। यदि कश्चन पदार्थः तस्य निन्दा क्रियते चेत् अथवा स्तुतिः न क्रियते चेत् तादृशपदार्थं वयं न स्वीकुर्मः। यस्य स्तुतिः क्रियते अयं समीचीनः इति उच्यते चेत् तादृशपदार्थः अस्माभिः ग्राह्य आपणे अपि। अतः लोके अपि एतादृश उदाहरणानि अस्माभिः अवलोक्यन्ते। अनन्तरं होलाकाधिकरणन्यायः एकः वर्तते। तत्र जैमिनिः सम्पूर्णमपि भारतवर्षम् अखण्डं व्यवस्थापयति एतेन न्यायेन। वस्तुतः तत्र अस्मिन् अधिकरणे उच्यते प्राच्यैः होलाकाः कर्तव्याः उदीच्यैः उद्धृष्भादयः इति। अर्थात् प्राच्यैः होलाकोत्सवः कर्तव्यः, अन्यैः अन्यः इति कश्चन विषयः तत्र उपस्थापितः। तत्र जी महोदय। हाँ, अग्रेसारयतु। आमाम्। तत्र अयं विषयः वर्तते। तत्र किम् उच्यते इति चेत् एतादृश उत्सवः क्षेत्रसीमायाम् आचर्यते इति, परन्तु तत्र सिद्धान्तपक्षेन एकं सूत्रम् उच्यते, अपि वा सर्वधर्मः स्यात् तन्न्यायत्वात् विधानस्य। अर्थात् एतादृश आचाराणां सर्वधर्मत्वं जैमिनिः व्यवस्थापयति। अर्थात् एतादृश उत्सवाः सर्वैरपि आचर्यन्ते, न तु क्षेत्रविशेषेण एतादृशाः। अतः एतादृश उदाहरणानि एतादृश न्यायेन जैमिनिः सम्पूर्णस्यापि भारतवर्षस्य अखण्डतां स्थापयति। एवं च तत्र अन्यदपि एकम् उदाहरणं वर्तते अर्थवादाधिकरणे एव। तत्र पूर्णाहुत्या सर्वान् कामान् अवाप्नोति तरति मृत्युं। तत्र पूर्णाहुत्या सर्वानपि कामान् अवाप्नोति इति तत्र निर्देशः तत्र वर्तते। तत्र किं समाधानं ददाति, फलस्य कर्मनिष्पत्तेः तेषां लोकवत् परिमाणतः फलविशेषः स्यात्। अर्थात् वस्तुतः किं भवति, एकः कश्चन यागः अस्माभिः अनुष्ठीयते चेत् तस्य किञ्चित् अन्यत् फलं भवति, अन्यस्य यागस्य अन्यत् फलं भवति। अर्थात् एकेनैव कर्मणा सर्वमपि फलं न प्राप्यते। तदेव अत्र वदति, फलस्य कर्मनिष्पत्तेः तेषां लोकवत् परिमाणतः फलविशेषः स्यात्। अर्थात् सर्वाणपि फलानि कामे, तत्र जैमिनिः किं वदति इत्युक्ते एकेनैव तत्र कर्मणा सर्वमपि फलं प्राप्तुं न शक्यते। अर्थात् सः फलकामनां जैमिनिः न निराकरोति, अपि तु सर्वाणि फलानि कामयितुं प्रभवः, किन्तु तत्र अधिकारी सन् फलानि कामयेत्। अधिकारी विशेषेण तु विद्यायाः सामर्थ्यस्य च उपदेशः तत्र कृतः। एवं च कर्मसु अनुष्ठीयमानेषु कर्मानुसारं फलावाप्तुं सो अधिकारी भवति। तत्र लोके अपि अस्माभिः दृश्यते यत् अस्माकं किमपि पदं दृष्ट्वा यदि आवेदनं क्रियते चेत् सर्वादौ तत्र अस्माकं योग्यता का अस्ति तत् सर्वमपि परिलक्ष्य एव अस्माभिः आवेदनं क्रियते। अतः प्रत्येकस्यापि कर्मणः तद् भिन्नं भिन्नम् एव फलं भवति इति तत्र विचारः कृतः। एवं च एकः कश्चन न्यायः तत्र उक्तः,
क्षामेष्टि न्यायः इति। अस्मिन् न्याये किमुच्यते इत्युक्ते यदि तत्र पुरोडाशस्य कश्चन भागः यदि दहति चेत् तस्य कश्चन प्रायश्चितः तत्र प्रायश्चितम् उक्तं वर्तते, तर्हि तद् सम्पूर्णस्यापि पुरोडाशस्य नाशे सति तत् कर्तव्यम् अथवा किञ्चित् दहने एव कर्तव्यम् इति तत्र सन्देहः भवति। तत्र सम्पूर्णस्यापि पुरोडाशस्य दहने एव तत् कर्तव्यम् इति सिद्धान्तपक्षः। लोके अपि एतादृश अस्माभिः उदाहरणं तद् दृश्यते। यथा यदि वयं किमपि कार्यं स्वीकुर्मः, तद् यदि सम्पूर्णतया अस्माभिः तत्र साफल्यं न प्राप्यते, अथवा यथा एकम् उदाहरणं वदामि, यथा सर्वकारेण 5 वर्षीययोजनासु कश्चन कार्य आरम्भः क्रियते, तर्हि तस्य 5 वर्षेषु यदि 100% यदि तत् कार्यं न समाप्यते, किञ्चित् वा तत् कार्यं यदि परिसमाप्यते चेत् तत्र अस्माभिः कार्यस्य वैफल्यमिति वक्तुं न शक्यते। यतोहि किञ्चित् तु तत्र अर्धं वा कार्यं समाप्तम्, एतावत् वा यदि समाप्तं चेदपि तस्य कार्यस्य साफल्यमेव इति किञ्चित् चिन्तनीयम्। तत्र यदि किञ्चिदपि लेशमात्रमपि कार्यं तत्र न साध्यं भवति तर्हि कदाचित् अस्माभिः असाफल्यम् इति वक्तुं शक्यते। एतादृशम् एव तत्र क्षामेष्टि न्यायः किञ्चित् वर्णितं वर्तते। एवं रूपेण मीमांसाशास्त्रस्य लोकोपयोगिता विषये मया अयं कश्चन प्रयासः अत्र विहितः। एवं प्रतिपाद्य अहं विरमामि। एवं च सर्वान् अपि अहं प्रणम्य धन्यवादान् च ज्ञापयामि। अस्तु प्रशान्त अस्तु। अद्य अस्माकम् आधारपुरुषः राजेश कुमार गुर्जर महोदयः सम्यक् रूपेण मीमांसाशास्त्रस्य लोकोपयोगिता इति विषये अत्र उक्तवन्तः। अत्र मीमांसा शब्दस्य कथं निष्पत्तिः भवति अस्मिन् प्रसंगे मानवपूजायाम् इति धातोः मीमांसा शब्दस्य उत्पत्तिः इति ते अत्र प्रतिपादितवन्तः। वेदवाक्यानां विचारः अत्र क्रियते। तत्र मीमांसायाः परंपरा आचार्य परंपरा एव वर्तते। यतोहि ब्रह्मा प्रजापतये प्रोवाच ततः अनन्तरं ऋषिभ्य एवं प्रकारेण मीमांसायाः अत्र प्रचार प्रसारः परंपरा आचार्य परंपरा माध्यमेन अभवत्। अतः मीमांसा भवति अपौरुषेया। वेदस्य अपौरुषेयत्वात् अत्र मीमांसा अपि अपौरुषेया इति उच्यते। तत्र मीमांसा शास्त्रस्य प्रयोजन विषये अस्माकम् आचार्याः अत्र उक्तवन्तः। धर्माधर्म कर्तव्य बोधः भवति अस्य प्रयोजनम्। कर्मकाण्डस्य बोधः मीमांसा शास्त्रस्य प्रयोजनम्। अनुष्ठानस्य अंगानि अत्र निरूपितानि सन्ति। पुनश्च धर्मस्य व्याख्यानम् अस्य मुख्य प्रयोजनम् इति हेतु पुनश्च मीमांसा शास्त्रं वाक्यशास्त्रमपि उच्यते। वयं जानीम षड् दर्शनेषु मीमांसा दर्शनम् अपि अन्तर्भुक्तं वर्तते। अत्र 20 अध्यायाः सन्ति। तत्र पूर्वमीमांसायां 12 पूर्वमीमांसा भवति 12 अध्यात्मिका जैमिनी प्रणीता, यत्र यागयज्ञ कर्म काण्ड निरूपिका भवति पूर्वमीमांसा। अस्य अंतर्गतानि लोको व्यवहार नियमार्थं मनु याज्ञवल्क्यादिभिः बहूनि धर्मशास्त्राणि अत्र विरचितानि। उत्तरमीमांसा 4 अध्यायात्मिका
तत्र वेदव्यास प्रणीता ब्रह्म निरूपिका भवति। अस्या नाम भवति वेदांत। तत्र अपर अध्याय चतुष्टयं तत्र शंकर प्रणीतम् उपासना काण्डं यत् षड्दर्शन बहिर्भूतं वर्तते। अत्र प्रमाणादयः प्रसंगान्तः 12 पदार्थाः क्रमात् 12 अध्यायानां निरूपिता विषयाः सन्ति। एतत्तु मीमांसा शास्त्रस्य सामान्यं परिचयं वर्तते, वयं जानीमः। तत्र मीमांसा शास्त्रे कथं लौकिक न्यायाः सन्निविष्टाः सन्ति, यथा व्याकरणे तत्र बहवः न्यायाः परिदृश्यन्ते, तथैव मीमांसा शास्त्रे अपि न्यायः विद्यते। जे न्यायः लोकोपयोगिनः भवन्ति, यथा नष्टाश्वदग्ध न्यायः वयं ते सम्यक् रूपेण अत्र व्याख्यातवन्तः। एकस्य अश्वनष्टः अपरस्य रथदग्धः, तर्हि कथं तौ कार्यं सम्पादितवन्तौ अस्मिन् विषये ते सम्यक् लौकिक उदाहरणम् अत्र उपस्थापितवन्तः। पुनश्च काकाक्षी गोलक न्यायः, अर्थात् काकस्य चक्षु तत्र गोलकं भवति, अर्थात् अस्य न्यायस्य तात्पर्यं भवति एका क्रिया कदाचित् द्व्यर्थकरी भवति। पुनश्च काशकुशावलम्बन न्याय वयं जानीमः। अत्र अस्माकं लोकप्रवादोऽपि वर्तते, यः कश्चन जनः जले निमग्न भवति, सन्तरणं स न जानाति, स यदि अग्रे सामान्यं तृणं पश्यति तं तृणं धृत्वा जलात् बहिः आगन्तुं यतते। तथैव अत्र मीमांसा शास्त्रे तत्र काशाकुशावलम्बन न्याय अपि वर्तते। पुनश्च अर्थवादाधिकरणे विधेयस्य स्तुतिः तत्र कथं वर्तते, तत्र सामेष्टिन्यायः अस्मिन् प्रसंगे अस्माकम् आचार्याः तत्र मीमांसा विषये अत्र सम्यक् उपस्थापितवन्तः। तत्र सामान्यतः वयं जानीमः मीमांसा तत्रैव भवति यदा कदाचित् वादो विवादो वा जायते इति हेतोः कर्मकाण्डेन मुख्यः अथवा ज्ञानकाण्डेन तत्र यज्ञ सम्पादनेन कथं वयं ब्रह्मप्राप्ति करिष्यामः, अथवा तत्र वेदान्तवाक्यालोचनेन कथं वा मोक्षः भविष्यति, अयं भवति विवादः। तस्य विवादस्य समाधानं मीमांसा यत्र वर्तते, वस्तुतः सामान्यरूपेण एवं वयं वक्तुं पारयामः। वस्तुतः तत्र पूर्वमीमांसा उत्तरमीमांसा रूपेण एवं प्रकारेण मीमांसा शास्त्रस्य विभागद्वयं वर्तते इति हेतोः अस्माकम् आधारपुरुषाः अत्र सम्यक् आलोचितवन्तः। मन्ये अत्र ये सर्वे अस्माकं शोधछात्राः गवेषकाः अपि च मार्गप्रदर्शकाः अत्र संयोजिताः सन्ति, तेषां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः अहं राजेश कुमार गुर्जर महोदयेभ्यः व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अहं पश्यामि अस्माकं कार्यक्रमे भवन्तः जानन्ति इदानीम् अस्माकं व्यासश्री परिवारस्य कार्यक्रमः न केवलं भारतवर्षे, भारतात् बहिरपि अत्यन्तं प्रशंसनीयः वर्तते। इति हेतोः बहवः विद्वांसः भारतात् बहिरपि अत्र संयोजिताः सन्ति। इदानीम् अहं पश्यामि आनन्दी नागशेपं, विवेकानंद सेठी, चंदन महंती, तत्र अस्माकं वरिष्ठः आचार्यः साहित्यशास्त्रे कृतभूरि परिश्रमः धर्मानंद राउत महोदयः, अस्माकं वैज्ञानिकाः डी प्रमोद महोदयः अत्र संयोजिताः सन्ति, डॉक्टर देवाशीष पाणिग्राही महोदयः, गंगाधर मेहर विश्वविद्यालयतः अस्माकं डॉक्टर सुनेली दे महोदयः, डॉक्टर गार्गी दे झारखंडतः गतिकृष्ण पाणिग्राही महोदयः, तत्र मणिपुरतः हृदांगयम महोदयः, तत्र झांसीराणी महंती, कृष्णकांत आचार्य, नम्रता डोरा, केरलतः नारायण नंबोदरी महोदयः, रूपजीत बोस शोधछात्रः, मातृकल्पः सावित्री सत्पथी महोदयः, सुशीला देवी हुईराम, अपि च अस्य कार्यक्रमस्य ये भवन्ति निर्देशकाः उमाकान्त पंडा महोदयः अत्र सर्वे उपस्थिताः सन्ति। इतः पूर्वम् अस्माकं
बहवः विद्वांसः संयोजिता आसन् इदानीम् अहं ते न सन्ति इति हेतोः सर्वेभ्यः उपस्थितेभ्यः विद्वत्तल्लजेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। आगामिनि भानुवासरे कार्यक्रमविषये यदि काचित् सूचना वर्तते तर्हि तां सूचनाम् उपस्थापयितुम् इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयकान् आचार्यान् बुद्धेश्वर षडङ्गी महोदयान्। आचार्य। अस्तु, धन्यवादाः प्रशान्त कुमार मोला महोदय, अस्माकं संयोजकाः वैयाकरणाः राजेश गुर्जर महोदयेन सम्यक्तया एव मीमांसा शास्त्रस्य सामान्य परिचयः प्रदत्तः। इतः परं तेषां कृते कस्यचित् गभीरविषयस्यैव दायित्वं प्रदास्यते। ते तत्रापि निवेशन्ति, यथा विधि व्यवस्था, विधि फलपूर्वविधि, पुनश्च मीमांसायां वेदमन्त्राणां विचारकाले समुपस्थिताः शङ्काः, पुनश्च तासां समाधानं कथं भवति इत्यादि विषयेषु चर्चा भविष्यति। आगामिनि भानुवासरे काव्यशास्त्रमूलकृते चर्चा भविष्यति। इदानीं समयः विशेषः नास्ति, यतः अनुरुद्धे अस्माकं पण्डा महोदयाः ते तु शान्तिमन्त्रम् उपस्थापयन्तु। उमाकान्त पण्डा महोदय, बहुत अच्छा गुरुजी जी, बहुत अच्छा। परमात्मने नमः। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थं मंगलमातरम्। सर्वे जयतु भारत जयतु व्यासायनं योगसन्धानं। सर्वेभ्यो नमो नमः। अस्तु। सर्वेभ्यो नमो नमः। पुनः मिलामः।